ॐ ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रं संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितम्। नमो नमः। मम नाम निरोष्ठा। अहं सैन्ड्रमोन् केन्द्रस्य कार्यकर्त्री अस्मि। मासिकभाषणमालायाम् अद्यतनकार्यक्रमे सर्वेभ्यः हार्दं स्वागतं व्याहरामि। पूर्वं शास्त्राणां काव्यानां च विषये बहूनि उत्तमानि भाषणानि आसन्। यतोहि संस्कृतभारत्याः ध्येयवाक्यं सम्भाषणतः शास्त्रपर्यन्तम् इति विद्यते, वयम् अद्य सम्भाषणविषये अपि किञ्चित् अवधानं दद्मः। अस्मान् बोधयितुं संस्कृतभारती केनडातः दिशामहोदया समागता अस्ति। सा बहुभ्यः वर्षेभ्यः बालान्, युवकान्, प्रौढान् च पाठयन्ती अस्ति। स्वागतं दिशामहोदये। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। नमस्सर्वेभ्यः। अमेरिकादेशे कुत्रचित् अक्टोबर् मासः हिन्दू हेरिटेज् मन्त् इति आचर्यते। केनडा देशे तु कुत्रचित् नवेम्बर् मासः आचर्यते। हेरिटेज् अथवा संस्कृतिविषये वयं किमपि कर्तुम् इच्छामः चेत् संस्कृतं तु आवश्यकम् एव। संस्कृतेन विना संस्कृतिः न भवति इत्यपि वयं जानीमः एव। पुनः संस्कृतस्य प्रचारः प्रसारः इति विषयः भवति चेत् संस्कृतेन सम्भाषणम् इति मुख्यं भवति। अस्माकं संस्कृतभाषा सर्वसुखकरी भाषा अस्ति। सर्वविधं सुखं वयं प्राप्तुं शक्नुमः। एकं सुभाषितम् अस्ति, भाषासु मुख्या मधुरा दिव्या गीर्वाण भारती तत्रापि मधुरं काव्यं तस्मादपि सुभाषितम्। सुभाषितम् इत्युक्ते सम्यक् भाषितम्। केनापि उक्तानि उत्तमानि वाक्यानि यानि जीवनदर्शनतत्त्वानि द्योतयन्ति इत्युक्ते सुभाषितानि। अतः सम्भाषणं तु मधुरं मुख्यम् अस्ति एव। पुनः काव्यं, सुभाषितं, विज्ञानम्, आयुर्वेदः, योगशास्त्रं सर्वविधज्ञानम् अस्ति एव अस्माकं संस्कृतवाङ्मये। एवं चिन्तयन्तु, एका निधिपेटिका अस्ति। तत्र बहूनि रत्नानि, आभरणानि, प्रभूतं धनं सर्वम् अस्ति। कथम् उद्घाटयामः? कुञ्चिका आवश्यकी ननु? तथैव अस्माकं संस्कृतवाङ्मये बहुविधज्ञानम् अस्ति। कुञ्चिका कुत्र? अस्माकं संस्कृतम् एव कुञ्चिका।
वयं संस्कृतं पठामः तर्हि सर्वविधज्ञानम् एवं प्राप्तुं शक्नुमः। किन्तु ज्ञानं तु सम्पादयामः, प्राप्नुमः च, प्रयोगः अपि आवश्यकः। प्रयोगे कथम् आनयामः? प्रथमसोपानम् अस्ति सम्भाषणम्। अस्माकं लक्ष्यम् अस्ति किल सम्भाषणतः शास्त्रपर्यन्तम् इति। तर्हि प्रथमसोपानं तु सम्भाषणम्। तथैव प्रयोगे आनयामः। अनन्तरं स्तरं प्रति स्तरं गच्छामः शास्त्रपर्यन्तम्। प्रथमं तत्र अभ्यासः आवश्यकः। प्रथमं सम्भाषण अभ्यासं कुर्मः। अनन्तरं शास्त्रेषु बहुविधज्ञानम् अस्ति। ततः आदर्श, आचारः, विचारः, आहारः कथं भवति, कथं भवतु इति सर्वं वयं जीवने आनेतुं शक्नुमः। किन्तु प्रथमं तु सम्भाषणम् आवश्यकम्। तथा प्रयोगः आवश्यकः एव। तत्सर्वं वयं यत् पठामः ज्ञानस्य प्रयोगः तु आवश्यकः। एका कथा अस्ति। एकः पुरुषः अस्ति। तस्य गृहे एकः शुकः। सः शुकः तु तत्र तस्मिन् गृहे मुक्ततया स्वेच्छया कुत्रापि सः डयते। सः पुरुषः प्रतिदिनं शुकेन सह वार्तालापं करोति, विविधखाद्यं तस्मै ददाति, बहु स्नेहं प्रदर्शयति तस्मै। प्रतिदिनं पुरुषः तं शुकं पाठयति। बिडालः तु शुकस्य शत्रुः खलु, अतः बिडालः आगच्छति चेत् उड्डयनं करोतु, नो चेत् बिडालः गृह्णाति इति प्रतिदिनं सः पाठयति। शुकः तु उत्तमः छात्रः। प्रतिदिनं तदेव रटति। बिडालः आगच्छति चेत् उड्डयनं करोतु। एकस्मिन् दिने पुरुषः बहिः गच्छति। शुकः तु गृहे एव। तदा बिडालः आगतः। शुकः तु कोणे पश्यति बिडालः अस्ति इति। सः चिन्तयति बिडालः आगच्छति चेत् उड्डयनं करोतु। अधुना बिडालः समीपम् आगच्छति। शुकः वदति बिडालः आगच्छति चेत् उड्डयनं करोतु। बहु समीपम् आगच्छति बिडालः। सः उच्चैः वदति बिडालः आगच्छति चेत् उड्डयनं करोतु, उड्डयनं करोतु। बहु शीघ्रम् उच्चैः वदति, किन्तु उड्डयनं न करोति। बिडालः बहु समीपम् आगच्छति। तस्य एवं ग्रहणमेव, तं ग्रहीतुम् एव उद्युक्तः भवति। तदा भाग्यवशात् सः पुरुषः आगच्छति, तं बिडालं वारयति, शुकं रक्षति। अधुना शुकः तु रक्षितः। किन्तु पुरुषः चिन्तयति शुकस्य ज्ञानम् अस्ति, किन्तु प्रयोगः नास्ति। प्रयोगः तु आवश्यकः, नो चेत् ज्ञानस्य किं प्रयोजनम्? अतः संस्कृतं वयं पठामः, तत्र अपि प्रयोगः आवश्यकः। कथं प्रयोगे आनयामः? प्रथमं सोपानं सम्भाषणम्। यत्र कुत्रापि अवसरः लभ्यते, शिबिरेषु, वर्गेषु, गृहेषु, बहिः मित्रैः सह यत्र कुत्रापि अवसरः भवति, वयं सम्भाषणं कुर्मः एव।
प्रतिदिनं कुर्मः, न अद्य न वा श्वः, प्रतिदिनं वयं नित्य अभ्यासः आवश्यकः। प्रतिदिनं वयम् अभ्यासं कुर्मः, तर्हि दृढीकरणं भवति, तस्य लाभः भवति। इतोपि एकां कथां वदामि। एकः सुन्दरः ग्रामः, तत्र एकं सुन्दरं गृहं। गृहे पितामहः तस्य पौत्रेण सह वसति। प्रतिदिनं पितामहः पौत्रेण सह गीताभ्यासं करोति। यथा पितामहः वदति तथैव पौत्रः वदति, सम्यक् अभ्यासं करोति। एकस्मिन् दिने पौत्रः पृच्छति पितामहं, हे पितामह, एतत् किमर्थं करोमि अहं? यत्किमपि वदामि तत् न अवगच्छामि। एतत् आवश्यकं वा? किमर्थं करोमि अहं? तदा तु पितामहः किमपि न वदति। किञ्चित् कालानन्तरं पितामहः तं पौत्रम् आह्वयति। हे वत्स, पश्यतु, अत्र कण्डोलः अस्ति। कण्डोलं स्वीकरोतु, पार्श्वे नदी प्रवहति, नदीं गच्छतु, ततः कण्डोले जलम् आनयतु। पौत्रः तु आनन्दितः, अस्तु पितामहः किमपि कार्यं दत्तवान्, अहं बहिः गच्छामि, सम्यक् कृत्वा जलम् आनयामि इति सः आनन्देन कूर्दनं कृत्वा नदीं प्रति गच्छति। अधुना हस्ते कण्डोलः तु अस्ति। सः नदीं गच्छति, तत्र कण्डोले जलं स्थापयति। किन्तु कण्डोलः कः? सर्वे जानन्ति किल, यत्र वयं फलानि एवं स्थापयामः, तत्र तु रन्ध्राणि सन्ति कण्डोले। सः जलं स्वीकरोति, किन्तु रन्ध्राणि सन्ति, अतः जलं पतति। सः पुनः प्रयत्नं करोति, किन्तु जलं न तिष्ठति, पतति एव। पुनः पुनः करोति, किन्तु अधुना जलं तु न तिष्ठति। सः चिन्तयति, कथं करोमि, कथम् एतत् साधयामि? सः चिन्तयति, धावामि अधुना। कण्डोले जलं स्थापयति, शीघ्रं शीघ्रं धावित्वा गच्छति। किन्तु गृहं प्राप्नोति, तावता तु जलं पतति, न तिष्ठति एव। अधुना सः असफलः, श्रान्तः पितामहं वदति, हे पितामह, अत्र कथं जलम् अहम् आनयामि? जलं न तिष्ठति एव, पश्यतु, कथम् अत्र जलं स्थापयामि, कथम् आनयामि? पितामहः वदति, ओ अस्तु, तद् पश्यतु पात्रं, तं कण्डोलं पश्यतु एकवारम्। आश्चर्यचकितः पौत्रः तत्र पश्यति चेत् अधुना कण्डोलः तु स्वच्छः। पूर्वं तु बहु मलिनम् आसीत् तत् पात्रम्, अधुना तु तत् पात्रं लसति। बहु सम्यक् स्वच्छं सुन्दरं पात्रम् अभवत्। सः वदति, मम तु अवधानमेव तत्र न आसीत्, मम अवधानं तु केवलं जलम् अस्ति वा, जलं तत्र तिष्ठति वा, तत्रैव आसीत्। किन्तु अधुना कियत् सम्यक् पात्रम् अभवत्। तर्हि पितामहः वदति, भवान् प्रतिदिनं गीताभ्यासं करोति खलु, तथा मनःशुद्धिः भवति। यथा वयं जले पात्रं पुनः पुनः स्थापयामः, पात्रस्य शुद्धिकरणं भवति, तथा वयं पुनः पुनः गीताभ्यासं कुर्मः, संस्कृतेन सम्भाषणं कुर्मः, नित्याभ्यासं कुर्मः, तदा मनःशुद्धिः भवति, चित्तशुद्धिः भवति, वाक्शुद्धिः भवति। शुद्धिकरणं तु भवति, अनन्तरं शान्तिः अपि भवति, स्मरणशक्तिः वर्धते इत्यादि बहवः लाभाः भवन्ति एव नित्य अभ्यासं कुर्मः चेत्।
एवम् अस्माकं सर्वतोमुखी विकासं वयं साधयितुं शक्नुमः नित्य अभ्यासं कुर्मः चेत्। एवम् अज्ञानरूपी मलिनता अपगच्छति, ज्ञानप्रकाशः उद्भवति। गीतमस्ति खलु, संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु, यत्र यत्र गच्छसि पश्य तत्र संस्कृतं, संस्कृतेः संरक्षणं कुरु, संस्कृतेन सम्भाषणं कुरु। एवं वयं प्रतिदिनं संस्कृतेन सम्भाषणं कुर्मः, जीवनस्य परिवर्तनं कर्तुं शक्नुमः। भगवते मात्रे च एवं एक प्रार्थना पुष्पं समर्पयामः, यत् न केवलम् अस्माकं जीवनं संस्कृतमयं भवतु, किन्तु अस्माकं जीवनं संस्कृतमेव भवतु। संस्कृतम् इत्युक्ते सम्यक् कृतं। प्रतिक्षणम् अस्माकं जीवनं संस्कृतं भवेत् इति प्रार्थयामः। इति उक्त्वा विरमामि। तिषं धन्यवादः। जयतु संस्कृतं विश्वपोषकम्। संस्कृतेन सम्भाषणं किमर्थं करणीयं, कथं करणीयं च इति सरलया रीत्या कथामाध्यमेन दिशामहोदया अद्य निरूपितवती। भाषणं सर्वेभ्यः प्रेरणादायकम् आसीत् इति भावयामः। महोदयायै हार्दं कृतज्ञं निवेदयामि। वीक्षकेभ्यः श्रोतृभ्यः च धन्यवादान् समर्पयामि। अधुना शान्तिमन्त्रेण कार्यक्रमं समापयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।